सुंदरी भगवंतो भांदो देवदेवस्य अखिलांडगौरी ब्रह्मांड नायकस्य धननिष्कलस्वरूपस्य दक्षिणविश्वादीतपुण्यपरिपूजस्य सर्वज्ञ सर्वान्तर्यामित्यस्य सर्वगुणगणविभूषणस्य अस्यां श्रीकैलैनगर्यां त्रिपुरसुन्दरी समेत सौन्दर्येश्वरस्वामिनः अस्मिनालये अनुष्ठ्यमानसां भक्तैकमहोत्सवे यागशालात्रमो सौरादिदण्डपर्यन्त यागशालात्रमनिर्मां कमिरोक्तं यदा शास्त्रानुगम् एतत् भूयादि भवन्तो महागौरवन्तो अस्मिन् आलये अस्मिन् स्वामिनः कृपयाः अस्मिनालये ज्ञानम् आवाहनादि समस्तभूजालङ्कारिज्यवस्त्रोपवीत दिव्यगङ्गान्लेपन देववट्टमगुणकुण्डलहार केयूररूपरत्नाभरण शिवसिकामणिपरिष्कृतकनकविराज तुल्यमाल्य अलङ्काराभ्य दत्तत्रयादि जीवन्त्यासमुद्रादृशभाग्य आत्मन अद्य पुष्पदानान्तैः धूपदीपनित्यानित्योत्सवं भूयाद्रिभवन्तो महान्तोर्नन्दो अस्मिन् स्वामिनः कृपयाः अस्मिनालये नित्यपूजाजागेशेषाचार्य विशेषानन्दराचार्य साधकपादिकभुजानगस्तारीय परम्परासिद्धिप्रयोगोयाद्रि भवन्तो महान्तोर्नन्दो अस्मिन् आलये नित्य अनुष्ठानक्रियेतत् भूयाद्रि भवन्तो महान्तोर्नन्दो अस्मिन् समये सन्दर्शनागत देवदागत मण्डलागत निर्वीभूतवृत्तगीतवाद्य संशोधित साधुवर्णसहस्रकोटिजन संसेवितोत्सवं भूयाद्रि भवन्तो महान्तोर्नन्दो अस्मिन् आलये अस्मिन् दिने सैन्यमहापुरुषस्य रत्नगत्तिरुनाम् उभयगत्तिरुनां जनक्षेमस्थैर्यवीर्यवति ऐरावत्य ऐश्वर्यादिप्रदो भूयाद्रि भवन्तो महान्तोर्नन्दो अस्मिन् स्वामिनः कृपयाः अस्मिन् आलये स्वभूता निजोक्तदा दाद्रं दागोपाङ्गं नित्याङ्गं भूयाद्रि भवन्तो महान्तोर्नन्दो अस्मिन् समये आदयानाम् अनादयानां भक्तानां क्षेमस्थैर्यवीर्यवति ऐरावत्य ऐश्वर्यादिप्रदो भूयाद्रि भवन्तो महान्तोर्नन्दो अन्नज्ञानेभ्यादित्यादीनां नवानां गृहाणां शुभम् आनुकूल्यं भूयाद्रि भवन्तो महान्तोर्नन्दो अस्मिन् आलये सर्वे जनाः सुखिनो भवन्तु समस्तसन्मङ्गलानि भवन्तु अयं धर्मः सर्वोत्तराभिरस्तु सर्वं श्री त्रिपुरसुन्दरी समेत सौन्दर्येश्वरस्वामी भावार्पण अस्तु ओम्।